තමන්ගේ ජීවිතයේ එක් පියවරක් හෝ ඉදිරියට යන්න වෙරදරන කෙනෙක් නම් ඔබ තෝරාගෙන තියෙන්නේ ඒ සඳහා හොඳම වීඩියෝවයි. ජීවිතයේ කිසිම දෙයක් උත්සාහ නොකර ළඟා කරගන්නට නොහැකි බව ඕනම කෙනෙක් දන්න කාරණාවක්. නමුත් ඔබ එසේ වෙහෙස මහන්සි වී උත්සාහ කළත් තමන් අරමුණු කරගත් ඉලක්කයන් ඉටු නොවන විට අධෛර්යමත් වීම සාමාන්‍යයෙන් ඕනම කෙනෙක්ට සිදුවන දෙයක්. එසේ අධෛර්යමත් නොවි ජීවිතය සාර්ථක කර ගැනීම සඳහා නොයෙකුත් ග්‍රහ දෝෂ, අමනුෂ්‍ය දෝෂ වලින් ඔබට එන බාධක ජය ගැනීමට අප රැගෙන එන බලගතු මන්ත්‍ර උපකාරී වන බව ඔබ හොඳින්ම දන්න කාරණාවක්. ඉතින් අද අප ඔබට රැගෙන එන්නේ ඊතා ඉක්මන් ප්‍රතිඵලගෙන දෙන බලගතු ලක්ෂ්මී මන්ත්‍රයක්. ඔබට ඇති සියලු ග්‍රහ දෝෂ, අමනුෂ්‍ය බලපෑම් දුරු වෙලා ඔබේ ජීවිතය මිල මුදලින් හා ධන සම්පත් වලින් සපිරේවා කියලා හිතින් මෙනෙහි කරමින් මේ බලගතු මන්ත්‍රය අහන්නට පුළුවන්. එසේම ඔබේ රැකී රක්ෂාවේ ව්‍යාපාරයේ දියුණුව ඉතා ඉක්මනින් ලබා ගැනීම සඳහා 1008 වාරයක් ජීවම් කරන ලද ධන ලක්ෂ්මී යන්ත්‍රය හා ලක්ෂ්මී රූපය ලබා ගන්නට පුළුවන්. ලක්ෂ්මී දෙවියන් වැඩ සිටින ඕනෑම ව්‍යාපාරයක් මේ තරම් කලකට අසාර්ථක වී නම් නැහැ. එබැවින් ඔබත් දැන්ම 0.74යි 0.22යි 0.600 අංකයට ඇමතුමක් ලබා දී ඔබට අවශ්‍ය යන්ත්‍රය හා ලක්ෂ්මී රූපය නිවසටම ගෙන්වා ගන්නට පුළුවන්. මෙතැන් සිට පහසු ඉරියව්වකින් සැරසී ධනලක්ෂ්මී මන්ත්‍රය ශ්‍රවණය කරන්න. එසේම ලක්ෂ්මී මෑණියගේ පිහිට ආශිර්වාදය ලැබේවා කියලා මෙනෙහි කරමින් මෙම බලගතු වීඩියෝවට ලයික් කර ඔබේ ප්‍රාර්ථනය කමෙන්ට් කරන්න අමතක කරන්න එපා. ඒ වගේම දිගටම මෙවැනි වටිනා වීඩියෝ නැරඹීම සඳහා මන්ත්‍ර channelය subscribe කර තබා ගන්න. नमः कमलवासिन्यै नारायण्यै नमो नमः कृष्णप्रियायै सततं महालक्ष्म्यै नमो नमः पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः सर्वसम्पत्स्वरूपिण्यै सर्वाराध्यै नमो नमः हरिभक्तिप्रदात्रै च हर्षदात्रै नमो नमः कृष्णपक्षस्थितायै च कृष्णेशायै नमो नमः चन्द्रशोभास्वरूपायै रत्नपद्मे च शोभने सम्पत्यधिष्ठातृ देव्यै महादेव्यै नमो नमः नमो वृद्धिस्वरूपायै वृद्धिदायै नमो नमः वैकुण्ठेय महालक्ष्मी या लक्ष्मी क्षीरसागरे स्वर्गलक्ष्मीरिन्द्रगेहे राज्यलक्ष्मी नृपालये गृहलक्ष्मीश्च गृहीणा गेहे च गृहदेवता सुरभिः सागरे जात दक्षिणायज्ञकामिनी अदितिर्देवमाता त्वं कमला कमलालये स्वाहा त्वं च हविर्दाने कन्यादाने स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसा वर्जिता च वरदा शारदा शुभा परमार्थप्रदा त्वं च हरिदास्य प्रदा परा यया विना जगत्सर्वं भस्मीभूतमसारकं जीवन्मृतं च विश्वं च शश्वत् सर्वं यया विना
सर्वेषां च परामाता सर्वबान्धवरूपिणी धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी यथा माता स्तनं धानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपतः मातृहीनस्तनां धस्तु स च जीवति दैवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितम् सुप्रसन्नस्वरूपा त्वं मां प्रसन्ना भवाम्बिके वैरिग्रस्तं च विषयं देहि मह्यं सनातनी अहं यावत् त्वया हीन बन्धुहीनश्च भिक्षुक सर्वसम्पद्विहीनश्च तावदेव हरिप्रिये ज्ञानं देहि च धर्मं च सर्वसौभाग्यमीप्सितं प्रभावं च प्रतापं च सर्वाधिकारमेव च जयं पराक्रमं युद्धे परमैश्वर्यमेव च जयं पराक्रमं युद्धे परमैश्वर्यमेव च नमः कमलवासिन्यै नारायण्यै नमो नमः कृष्णप्रियायै सततं महालक्ष्म्यै नमो नमः पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः सर्वसम्पत्स्वरूपिण्यै सर्वाराध्यै नमो नमः हरिभक्तिप्रदात्रै च हर्षदात्रै नमो नमः कृष्णपक्षस्थितायै च कृष्णेशायै नमो नमः चन्द्रशोभास्वरूपायै रत्नपद्मे च शोभने सम्पत्त्यधिष्ठातृ देव्यै महादेव्यै नमो नमः नमो वृद्धिस्वरूपायै वृद्धिदायै नमो नमः वैकुण्ठेय महालक्ष्मी या लक्ष्मी क्षीरसागरे स्वर्गलक्ष्मीरिन्द्रगेहे राज्यलक्ष्मी नृपालये गृहलक्ष्मीश्च गृहीणा गेहे च गृहदेवता सुरभिः सागरे जात दक्षिणायज्ञकामिनी अदितिर्देवमाता त्वं कमला कमलालये स्वाहा त्वं च हविर्दाने कन्यादाने स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसा वर्जिता च वरदा शारदा शुभा परमार्थप्रदा त्वं च हरिदास्य प्रदा परा यया विना जगत्सर्वं भस्मीभूतमसारकं जीवन्मृतं च विश्वं च शश्वत्सर्वं यया विना सर्वेषां च परामाता सर्वबान्धवरूपिणी धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी
यथा माता स्तनं धानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपतः। मातृहीनस्तनां धस्तु स च जीवति दैवतः। त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितम्। सुप्रसन्नस्वरूपा त्वं मां प्रसन्ना भवाम्बिके। वैरिग्रस्तं च विषयं देहि मह्यं सनातनी। अहं यावत् त्वया हीन बन्धुहीनश्च भिक्षुक सर्वसम्पद्विहीनश्च तावदेव हरिप्रिये। ज्ञानं देहि च धर्मं च सर्वसौभाग्यमीप्सितं प्रभावं च प्रतापं च सर्वाधिकारमेव च। जयं पराक्रमं युद्धे परमैश्वर्यमेव च। जयं पराक्रमं युद्धे परमैश्वर्यमेव च। नमः कमलवासिन्यै नारायण्यै नमो नमः। कृष्णप्रियायै सततं महालक्ष्म्यै नमो नमः। पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः। पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः। सर्वसम्पत्स्वरूपिण्यै सर्वाराध्यै नमो नमः। हरिभक्तिप्रदात्रै च हर्षदात्रै नमो नमः। कृष्णपक्षस्थितायै च कृष्णेशायै नमो नमः। चन्द्रशोभास्वरूपायै रत्नपद्मे च शोभने। सम्पत्त्यधिष्ठातृ देव्यै महादेव्यै नमो नमः। नमो वृद्धिस्वरूपायै वृद्धिदायै नमो नमः। वैकुण्ठेय महालक्ष्मी या लक्ष्मी क्षीरसागरे स्वर्गलक्ष्मीरिन्द्रगेहे राज्यलक्ष्मी नृपालये। गृहलक्ष्मीश्च गृहीणा गेहे च गृहदेवता। सुरभिः सागरे जात दक्षिणा यज्ञकामिनी। अदितिर्देवमाता त्वं कमला कमलालये। स्वाहा त्वं च हविर्दाने कन्यादाने स्वधा स्मृता। त्वं हि विष्णुस्वरूपा च सर्वधारा वसुन्धरा। शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा। क्रोधहिंसा वर्जिता च वरदा शारदा शुभा। परमार्थप्रदा त्वं च हरिदास्य प्रदा परा। यया विना जगत्सर्वं भस्मीभूतमसारकम्। जीवन्मृतं च विश्वं च शश्वत्सर्वं यया विना। सर्वेषां च परा माता सर्वबान्धवरूपिणी। धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी। यथा माता स्तनं धानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपतः।
मातृहीनस्तनान्धस्तु स च जीवति दैवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितम्। सुप्रसन्नस्वरूपा त्वं मां प्रसन्ना भवाम्बिके वैरिग्रस्तं च विषयं देहि मह्यं सनातनी। अहं यावत् त्वया हीन बन्धुहीनश्च भिक्षुक सर्वसम्पद्विहीनश्च तावदेव हरिप्रिये। ज्ञानं देहि च धर्मं च सर्वसौभाग्यमीप्सितं प्रभावं च प्रतापं च सर्वाधिकारमेव च। जयं पराक्रमं युद्धे परमैश्वर्यमेव च। जयं पराक्रमं युद्धे परमैश्वर्यमेव च। नमः कमलवासिन्यै नारायण्यै नमो नमः। कृष्णप्रियायै सततं महालक्ष्म्यै नमो नमः। पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः। पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः। सर्वसम्पत्स्वरूपिण्यै सर्वाराध्यै नमो नमः। हरिभक्तिप्रदात्रै च हर्षदात्रै नमो नमः। कृष्णपक्षस्थितायै च कृष्णेशायै नमो नमः। चन्द्रशोभास्वरूपायै रत्नपद्मे च शोभने। सम्पत्यधिष्ठातृ देव्यै महादेव्यै नमो नमः। नमो वृद्धिस्वरूपायै वृद्धिदायै नमो नमः। वैकुण्ठेय महालक्ष्मी या लक्ष्मी क्षीरसागरे स्वर्गलक्ष्मीरिन्द्रगेहे राज्यलक्ष्मी नृपालये। गृहलक्ष्मीश्च गृहीणा गेहे च गृहदेवता सुरभिः सागरे जात दक्षिणा यज्ञकामिनी। अदितिर्देवमाता त्वं कमला कमलालये स्वाहा त्वं च हविर्दाने कन्यादाने स्वधा स्मृता। त्वं हि विष्णुस्वरूपा च सर्वधारा वसुन्धरा। शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा। क्रोधहिंसा वर्जिता च वरदा शारदा शुभा। परमार्थप्रदा त्वं च हरिदास्य प्रदा परा। यया विना जगत्सर्वं भस्मीभूतमसारकं जीवन्मृतं च विश्वं च शश्वत्सर्वं यया विना। सर्वेषां च परा माता सर्वबान्धवरूपिणी। धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी। यथा माता स्तनं धानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपतः। मातृहीनस्तनान्धस्तु स च जीवति दैवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितम्। सुप्रसन्नस्वरूपा त्वं
मां प्रसन्ना भवाम्बिके वैरिग्रस्तं च विषयं देहि मह्यं सनातनी अहं यावत् त्वया हीन बन्धुहीनश्च भिक्षुक सर्वसम्पद्विहीनश्च तावदेव हरिप्रिये ज्ञानं देहि च धर्मं च सर्वसौभाग्यमीप्सितं प्रभावं च प्रतापं च सर्वाधिकारमेव च जयं पराक्रमं युद्धे परमैश्वर्यमेव च जयं पराक्रमं युद्धे परमैश्वर्यमेव च नमः कमलवासिन्यै नारायण्यै नमो नमः कृष्णप्रियायै सततं महालक्ष्म्यै नमो नमः पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः सर्वसम्पत्स्वरूपिण्यै सर्वाराध्यै नमो नमः हरिभक्तिप्रदात्रै च हर्षदात्रै नमो नमः कृष्णपक्षस्थितायै च कृष्णेशायै नमो नमः चन्द्रशोभास्वरूपायै रत्नपद्मे च शोभने सम्पत्त्यधिष्ठातृ देव्यै महादेव्यै नमो नमः नमो वृद्धिस्वरूपायै वृद्धिदायै नमो नमः वैकुण्ठेय महालक्ष्मी या लक्ष्मी क्षीरसागरे स्वर्गलक्ष्मीरिन्द्रगेहे राज्यलक्ष्मी नृपालये गृहलक्ष्मीश्च गृहीणा गेहे च गृहदेवता सुरभिः सागरे जात दक्षिणायज्ञकामिनी अदितिर्देवमाता त्वं कमला कमलालये स्वाहा त्वं च हविर्दाने कन्यादाने स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसा वर्जिता च वरदा शारदा शुभा परमार्थप्रदा त्वं च हरिदास्य प्रदा परा यया विना जगत्सर्वं भस्मीभूतमसारकं जीवन्मृतं च विश्वं च शश्वत्सर्वं यया विना सर्वेषां च परामाता सर्वबान्धवरूपिणी धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी यथा माता स्तनं धानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपतः मातृहीनस्तनां धस्तु स च जीवति दैवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितम् सुप्रसन्नस्वरूपा त्वं मां प्रसन्ना भवाम्बिके वैरिग्रस्तं च विषयं देहि मह्यं सनातनी।
अहं यावत् त्वया हीन बन्धुहीनश्च भिक्षुक सर्वसम्पद्विहीनश्च तावदेव हरिप्रिये ज्ञानं देहि च धर्मं च सर्वसौभाग्यमीप्सितं प्रभावं च प्रतापं च सर्वाधिकारमेव च जयं पराक्रमं युद्धे परमैश्वर्यमेव च जयं पराक्रमं युद्धे परमैश्वर्यमेव च नमः कमलवासिन्यै नारायण्यै नमो नमः कृष्णप्रियायै सततं महालक्ष्म्यै नमो नमः पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः सर्वसम्पत्स्वरूपिण्यै सर्वाराध्यै नमो नमः हरिभक्तिप्रदात्रै च हर्षदात्रै नमो नमः कृष्णपक्षस्थितायै च कृष्णेशायै नमो नमः चन्द्रशोभास्वरूपायै रत्नपद्मे च शोभने सम्पत्त्यधिष्ठातृ देव्यै महादेव्यै नमो नमः नमो वृद्धिस्वरूपायै वृद्धिदायै नमो नमः वैकुण्ठेय महालक्ष्मी या लक्ष्मी क्षीरसागरे स्वर्गलक्ष्मीरिन्द्रगेहे राज्यलक्ष्मी नृपालये गृहलक्ष्मीश्च गृहीणा गेहे च गृहदेवता सुरभिः सागरे जात दक्षिणायज्ञकामिनी अदितिर्देवमाता त्वं कमला कमलालये स्वाहा त्वं च हविर्दाने कन्यादाने स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसा वर्जिता च वरदा शारदा शुभा परमार्थप्रदा त्वं च हरिदास्य प्रदा परा यया विना जगत्सर्वं भस्मीभूतमसारकं जीवन्मृतं च विश्वं च शश्वत्सर्वं यया विना सर्वेषां च परामाता सर्वबान्धवरूपिणी धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी यथा माता स्तनं धानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपतः मातृहीनस्तनां धस्तु स च जीवति दैवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितम् सुप्रसन्नस्वरूपा त्वं मां प्रसन्ना भवाम्बिके वैरिग्रस्तं च विषयं देहि मह्यं सनातनी अहं यावत् त्वया हीन बन्धुहीनश्च भिक्षुक सर्वसम्पद्विहीनश्च तावदेव हरिप्रिये
ज्ञानं देहि च धर्मं च सर्वसौभाग्यमीप्सितं प्रभावं च प्रतापं च सर्वाधिकारमेव च जयं पराक्रमं युद्धे परमैश्वर्यमेव च जयं पराक्रमं युद्धे परमैश्वर्यमेव च।